हरिः ओम् नमो नमः। सच्चिदानन्दघनस्वरूपं परमात्मानं प्रणम्य मित्रविषये अहं किञ्चित् विवक्षुरस्मि। यतो हि मित्रं तु प्रीतिरसायनं, स्नेहस्य यदि रसायनमस्ति चेत् उत्तमं दिव्यौषधं, तर्हि मित्रं खलु। जीवने मित्रं परमावश्यकम्। सः पुण्यवान् मनुष्यः, यस्य मित्रेण सह सम्भाषः, यस्य मित्रेण सह संस्थितिः, यस्य मित्रेण सह भोजनं, ततो नास्ति ह पुण्यवान् इह इत्युक्ते संसारेऽस्मिन्। यतोहि सदा सर्वदा दुग्धस्य मूल्यम् अधिकं भवेत्, दुग्धमधिकं भवेत्, प्रमाणमधिकं भवेत् इति धिया दुग्धेन कथितं हे जल मयि त्वं समागच्छ। कीदृशी मित्रता, जलं समागतं, तस्य प्रमाणम् अधिकं जातं, जाते च प्रमाणे अधिके, सः विक्रेता उत वा सः ग्राहकः, जलम् अधिकमस्ति इति ज्ञात्वा जलस्य दाहनाय दग्धुं तेन चुल्लिकायाः उपरि पात्रमादाय तद् दुग्धसमन्वितं जलं स्थापितं। दुग्धेन विचारितम्, अहो मम कारणेन मम सखा दुःखमाप्नोति इति, तेन पात्राद् बहिः समागत्य तस्य वह्नेः उपरि स्वकीयः प्रक्षेपः कृतः तेन वह्निः शीतलताङ्गतः। सः ग्राहकः अपि विचारितवान्, ओ अधुना जलं तत् दग्धम् अधुना दुग्धमेव अस्ति खलु। मैत्री पुनः कीदृशी वर्तते, परस्परं तादृशं जीवनं भवतु। मित्रेण सह सहेतुकं संरक्षणं, सहेतुकं कार्यं, सहेतुकं व्यवहारजन्यं, व्यवहारात्मकं वा कार्यम्, एतत् सर्वं न भवति, कारणं विनैव। स्नेहः तु यतोहि मित्रस्य तु स्वभावात् हितं, माता मित्रं पिता चेति स्वभावात् तृतीयं हितम्, अन्यतो कार्यकारणभेदतः। अतः मित्रविषये यदि किमपि
विचिन्त्यते चेत् तर्हि मित्रस्य जीवनं कार्यं वीक्ष्य कारणं वीक्ष्य किमपि तादृशं सविशेषम् इति न, स्वभावतः एव हितमिच्छन्ति। अन्ये तु कार्यकारणभेदतः भवन्ति हितबुद्धयः। उक्तञ्च यत् कराविव शरीरस्य नेत्रयोरिव पक्ष्मणि, कराविव शरीरस्य नेत्रयोरिव पक्ष्मणि अविचार्य प्रियं कुर्यात्। मित्रं मित्रमुच्यते तन्मित्रं मित्रमुच्यते। हे अविचार्य प्रियं कुर्यात् तन्मित्रं मित्रमुच्यते तन्मित्रं मित्रमुच्यते। शरीरस्य करौ सर्वथा हितं कुरुतः, सदा सर्वदा शरीरस्य रक्षका विमौ, सदा सर्वदा येन केनापि प्रकारेण शरीरे हानिः न भवेत् तदर्थम् इमौ प्रयत्नं कुर्वन्तौ वर्तेते करौ। यतोहि अत्र किं कारणं, किमपि कारणं न, एकमेव शरीरस्य प्रियं कुर्यात् अथवा अहम् अथवा आवां यत्किमपि कुर्व वदामः, किन्तु करौ तथैव चिन्तयतः अथवा चिन्तयन्तौ वर्तेते, यत् अहं शरीरस्य प्रियं कथं भवेत्, मत्तः शरीरं सुरक्षितमेव भवेत् इति सर्वथा हस्तयोः चिन्तनम्। तत्र कारणं यदि केनापि कथ्यते चेत्, अत्र जिज्ञासा चेत् अविचार्य प्रियं कुर्यात्, किमपि विचारणीयमेव न, एकमेव लक्ष्यं शरीरस्य प्रियं भवेत्। ओ भविष्यति व्यवहारजन्यां बुद्धिं संस्थाप्य भविष्यति प्रत्युपकारतां यास्यति इति धिया न, अहम् अधुना करोमि अतः शरीरं करिष्यति इति धिया न, किन्तु एकमेव लक्ष्यम्। अतः कथितं कराविव शरीरस्य, अन्यच्च नेत्रयोरिव पक्ष्मणि, पक्ष्मा पक्ष्मणि पक्ष्माणि, पक्ष्मणि नेत्रयोः सर्वथा हितं चिन्तयति अथवा चिन्तयतः, पक्ष्मणि सर्वथा हितं चिन्तयतः, येन केनापि प्रकारेण नेत्रमणेः नेत्रयोः सम्पूर्णतया सुरक्षा भवेत्। किं कारणं, किमपि कारणं न, किं कर्तुम् इच्छसि अथवा इच्छतः प्रियमेव, अनयोः द्वयोः उदाहरणं प्रदाय, हस्तयोः पक्ष्मणि च उदाहरणं प्रदाय, यथा हस्तौ सदा सर्वदा शरीरस्य प्रियं कुरुतः, यथा पक्ष्मणि नेत्रयोः प्रियं कुरुतः, तथैव अविचार्य प्रियं कुर्यात् तद्
मित्रम इति कृत्वा तन्मित्रम मित्रमुच्यते तन्मित्रम मित्रमुच्यते। अस्तु, नमो नमः।